महाप्रभु श्री दधिबाबन को समर्पित एकमात्र सैटेलाइट चैनल जय दधिबाबन टीवी। चतुर्भुजो जगन्नाथ कण्ठशोभितौस्तुभः पद्मनाभो देवगर्भश्चन्द्र सूर्यविलोकनः जगन्नाथो लोकनाथो नीलाद्रिशः परोहरिः दीनबन्धुर्दया सिन्धुः कृपालुः जनरक्षकः। तार्क्ष्योऽध्यायः कल्पतरुः विमला प्रीतिवर्धनः बलभद्रो वासुदेवो माधवो मधुसूदनः दैत्यारिः पुण्डरीकाक्षो वनमाली बलप्रियः ब्रह्मा विष्णु वृष्णिवंशो मुरारिः कृष्णकेशवः। शूरः संसारपालकः एकोनेको मम प्रियो ब्रह्मवादी महेश्वरः द्विभुजश्च चतुर्बाहुः शतबाहुः सहस्रकाः पद्मपत्र विशालाक्षः पद्मगर्भ परोहरिः। सर्वदेवा प्रियंकरः विश्वव्यापी दारुरूपश्चन्द्र सूर्य विलोचनः गुप्तगन्धोपलब्धिश्च तुलसी प्रीतिवर्धनः जगदीशः श्रीनिवासः श्रीपतिः श्रीगदाग्रजः। कृपाविष्टः पद्मपाणि रमूर्तिर्जगदाश्रयः पद्मनाभो निराकारः निर्लिप्तः पुरुषोत्तमः कृपाकारः जगद्व्यापी श्रीकरः शङ्खशोभितः समुद्रकोटिगम्भीरो देवता प्रीतिदः सदा।
वसिष्ठो ब्रह्मपालकाः जगत्पतिः सुराचार्यो जगद्व्यापी जितेन्द्रियाः। कामदेवः कामपालः कामङ्गः कामवल्लभः शत्रुनाशी कृपासिन्धुर्कृपालुः परमेश्वरः देवत्राता देवमाता भ्राता बन्धुः पिता सखा बाणवृद्धस्तनूरूपो विश्वकर्मा बड़ो बड़ा। परमः परपालकः अकारादिमकारान्तो मध्योकारः स्वरूपधृक् स्तुतिस्थायी स्वमापाश्च स्वाहाकारः स्वधाकारः। जो रब मिले